वराह पुराणम् चतुर्दशोऽध्यायः श्राद्धे निमंत्रण योग्य ब्राह्मणादि निरूपणम् निमंत्रणादिकम् ब्राह्मण संख्यादिकम् भोजनायोपवेशनादिकथनम् श्राद्ध प्रकारः तत्राभ्यागतातिथे पूजन निर्णयः होम विधिः भोजन प्रकारः अभिश्रवणम् विकिरान्नदानादिः पिण्डदानादिकम् श्राद्धान्ते वैश्वदेवादि मार्कण्डेय उवाच ये तन्मे कथितं पूर्वं ब्रह्मपुत्रेण धीमता तनकानो येन विप्रर्षे ब्रह्मणान् शृणु साम्प्रतम् त्रिनाचिकेतस्त्रिमधोस्त्रिसुपर्ण षडङ्गवेत् वेदवेत् श्रोत्रियो योगे तथा वेज्योष्ठसामगः ऋत्विजं भागिनेयं च दौहित्रं श्वशुरं तथा जामातरं मातुलं च तपोनिष्ठं च ब्राह्मणम् पञ्चाज्ञभिरतं चैव शिष्यं सम्बन्धिनं तथा मातापितृरतं चैव एतच्छ्राद्धे नियोजयेत् मित्रदृक्कुणके चैव श्यावदन्तस्तथा द्विजः कन्यादोषयिता वह्ने वेदोज्य सोमविक्रये अभिशप्तस्ततस्तेन पिशुनो ग्रामयाजकः भृतकाद्यापकश्चैव भृतकाद्यापीतश्चयः परपूर्वापतिश्चैव मातापित्रोस्ततोज्जकः वृषलीसोतिपोष्यश्च वृषलीपतिरेव च तथा देवलकश्चापि श्राद्धे नार्हन्ति केतनम् प्रथमेह्निये बोधः कुर्यात् विप्राग्र्याणां निमन्त्रणम् आनिमन्त्रय द्विजान् गेहम् आगतान् भोजयेत् यतीन् पादशौचादिना गेहम् आगतान् भोजयेत् द्विजान् पवित्रपाणिराचान्तान् आसनेषुपवेशयेत् पितॄणाम् योजो युग्मान् देवानामपि योजयेत् देवानामेकमेकं वा पितॄणां च नियोजयेत् तथा मातामहश्राद्धं वैश्वदेवः समन्वितम् कुर्वीत भक्ति सम्पन्न सक्तन्त्रं वा वैश्वदेविकम् प्राङ्मुखं भोजभेद्विप्रं देवानामुभयात्मकम् पितृपैतामहानां च भोजयेच्चाप्योधङ्मुखान् पृथक्तयो केचिदाहुः श्राद्धस्य करणं द्विज एकत्रैकेन पाक्येन वदन्त्यन्ये महर्षयः विष्टरार्थं कुशान् दत्त्वा सम्पूज्यार्घविधानतः कुर्यादावाहनं प्राज्ञो देवानां तदनुज्ञया
यवाम्बुना च देवानां दद्यदर्घ्यं विधानवेत् सुगन्धधूपदीपांश दत्त्वा तेभ्यो यथाविधि पितॄणामपसकव्येन सर्वमेवोपकल्पयेत् अनुज्ञां च तत प्राप्य दत्त्वा दर्भान् द्विधा कृतान् मन्त्रपूर्वं पितॄणां तु कुर्यादावाहनं बुधः तिलाम्बुना चापसव्यं दद्यादर्ध्यादिकं बुधः काले तत्रातिथिं प्राप्तं मन्नकामं द्विजाद्वगम् ब्राह्मणैरभ्यनुज्ञातः कामं तमपि पूजयेत् योगिनो विविधैरूपैर्नराणामुपकारिणः भ्रमन्ति पृथिवीमेताम् अविज्ञातस्वरूपिणः तस्मादभ्यर्चयेत् प्राप्तं श्राद्धकाले तिथिं बुधः श्राद्धक्रिया फलं हन्ते द्विजेन्द्रा पूजितोऽतिथिः जो यात् व्यञ्जनं क्षारैर्वर्ज्यमन्नं ततो नले अनुज्ञाते द्विजैस्तैस्तो अनुज्ञातो द्विजैस्तैस्तोत्रिकृत्वा पुरुषर्षभ अग्नये कव्यवाहनाय स्वाहेति प्रथमाहुतिः सोमाय वै पितृमते दातव्या तदनन्तरम् वैवस्वताय चैवान्या तृतीया दीयताहुतिः हुतावशिष्टमल्पाल्पं विप्रपात्रेषु निर्वपेत् ततोऽन्नं हृष्टमत्यर्थम् अभीष्टमभिसंस्कृतम् दत्त्वा युषध्वमिच्छातो वाच्यमेतदनिष्ठुरम् भोक्तव्यं तैश्च तच्चित्तैर्मौनिभिः सुमुखैः सुखम् अक्रोध्यता अत्वरता देयं तेनापि भक्तितः रक्षोग्नमन्त्रपठनं भूमेरास्तरणं तिलैः कृत्वा ध्येयाश्च पितरस्त एव द्विजसत्तमाः कृत्वा ध्येयाश्च पितरस्त एव द्विजसत्तमाः पिता पितामहश्चैव तथैव प्रपितामहः मम तृप्तिं प्रयान्त्वद्य होमाप्यायितमूर्तयः पिता पितामहश्चैव तथैव प्रपितामहः मम तृप्तिं प्रयान्त्वद्य विप्रदेहेषु संस्थिताः पिता पितामहश्चैव तथैव प्रपितामहः तृप्तिं प्रयान्तो पिण्डेषु मया दत्तेषु भूतले पिता पितामहश्चैव तथैव प्रपितामहः तृप्तिं प्रयान्तु मे भक्त्या यन्मयैतदुदाहृतम् मातामहस्तृप्तिमुपैतु तस्य तथा पिता तस्य पिता ततोऽन्यः विश्वे तदेवा परमां प्रयान्तु तृप्तिं प्रणश्यन्तु च यातु धानाः यज्ञेश्वरो हव्य समस्तकव्यं भोक्ताव्ययात्मा हरिरीश्वरोऽत्र
तत्सन्निदानादपयान्तु सद्यो रक्षांस्य शेषान्यसुराश्च सर्वे तृप्तेष्वेतेषु विप्रेषु किरेतन्नं महीतले दद्यादाचमनार्थाय तेभ्यो वारि सकृत् सकृत् सुतृप्तैस्तैरनुज्ञातः सर्वेणान्नेन भूतले सलिलेन ततपिण्डान् समागृह्य समाहितः पितृतीर्थेन सलिलं तथैव सलिलाञ्जलिम् मातामहेभ्यस्तेनैव पिण्डांस्तीर्थेन निर्वपेत् दक्षिणाग्रेषु दर्भेषु पुष्पधूपादि पूजिताम् स्वपुत्रे प्रथमं पिण्डम् स्वपित्रे प्रथमं पिण्डं दद्यादुच्छिष्टसन्निधौ पितामहाय चैवान्यं तत्पित्रे च तथा परम् दर्भमूले लेपभुजः प्रीणये लेपघर्षणात् पिण्डे मातामहे तद्वद्गन्धमाल्यादि संयुतैः पूजयित्वा द्विजाग्र्याणां दद्यादाचमनम्बुदः पैत्रेभ्यः प्रथमं भक्त्या तन्मनस्को द्विजेश्वर सुस्वदेत्याशिषायुक्तां दद्याचक्त्या च दक्षिणां दत्त्वा च दक्षिणं तेभ्यो वाचयेत्वैश्वदेविकान् प्रीयन्तामिति ये विश्वे देवास्तेन इतिरये तते ते चोक्ते तैर्विप्रैः प्रार्थनीयास्तथाशिषः पश्चात् विसर्जयेद् देवान् पूर्वं पैत्रान् महामते माता महानामप्येवं सह देवैक्रमस्मृतः भोजने च स्वशक्त्या च दाने तद्वत् विसर्जने आपादशौचनात् पूर्वं कुर्यादेव द्विजन्मसु जानन्तं प्रथमं पित्र्यं तथा मातामहेषु च विसर्जयेत् प्रीतिवचः सम्मान्याभ्यर्थितांस्ततः निवर्तेतव्यनुज्ञात आद्वारान्तमनुव्रजेत् ततस्तु वैश्वदेवाख्यां कुर्यान्नित्यक्रियां ततः भुञ्जीया च समं पूज्य भृत्य बन्धुभिरात्मना एवं श्राद्धं बुधः कुर्यात् पित्र्यं मातामहं तथा श्राद्धैराप्याहिता दद्युः सर्वान् कामान् पितामहाः त्रीणि श्राद्धे पवित्राणि दौहित्र कुतः पस्तिलाः रजतस्य तथा दानं तथा सन्दर्शनादिकम् वर्ज्यस्तु कुर्वता श्राद्धं क्रोधोद्वग्गमामं त्वरा भोक्तुरप्यत्र विप्रेन्द्रत्रयमेतन्न संशयः विश्वे देवा सपितरास्तथा माता महाद्विज विश्वे देवा सपितरास्तथा माता महाद्विज
कुलं चाप्यायते पुंसां सर्वं श्राद्धं प्रकुर्वताम् सोमाधार पितृगणो योगाधारश्च चंद्रमाः श्राद्धं योगिनी युक्तं तु तस्मद् विप्रेन्द्र शश्यते सहस्रस्यापि विप्राणां योगी चेत्पुरतस्थितः सर्वान् भोक्तॄं तारयते यजमानं तथा द्विज मह्यं सनत्कुमारेण पूर्वकल्पे द्विजोत्तम कथितं वायुना चापि देवानां शम्भुना तथा ऋषीणां शक्तिपुत्रेण तथा मैत्रेय सञ्जिते भविष्यते क्रमात् यावन्मया ते कथितं द्विज इयं सर्वपुराणेषु सामान्या पैतृकी क्रिया एतत्क्रमात् कर्मकाण्डं ज्ञात्वा मुच्येत बन्धनात् एतदाश्रित्य निर्वाणं ऋषय संशितव्रताः प्राप्ता गौरमुखे दानीं त्वमप्येवं परो भव इति ते कथितं भक्त्या पृच्छतो द्विजसत्तम पितॄन्यष्ट्वा हरिं ध्यायेत्यस्तस्य किमतः परम् न तस्मात् परतपित्र्यं तन्त्रमस्तीति निश्चयः इति श्रीवराहपुराणे भगवच्छास्त्रे चतुर्दशोऽध्यायः।